तन्त्रमाध्यमेन भारतस्य अध्यक्षे भविष्यमाणस्य G20 सम्मेलनस्य ध्येयविषयस्य प्रतीकचिह्नस्य जालपुटस्य च अनावरणं करिष्यति। प्रवर्तमानवर्षस्य डिसेम्बर् मासस्य प्रथमदिनाङ्कात् भारतं G20 सङ्घटनस्य अध्यक्षतां निर्वक्ष्यति। हिमाचल प्रदेशे विधानसभा निर्वाचनेभ्यः प्रचाराभियानं द्रुतगत्या प्रवर्तते। भारतीय जनता पार्टी इति दलस्य कांग्रेस दलस्य अन्येषां दलानां च श्रेष्ठाः प्रचारकाः राज्ये प्रचाराभियाने रताः सन्ति। प्रदेशे नवम्बर मासस्य 12 दिनाङ्के मतदानानि भविष्यन्ति। विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः अद्य रूस देशस्य विदेशमन्त्रिणा सर्गेई लावरोवेण सह संवादं करिष्यति। उभयोः देशयोः विदेशमन्त्रिणौ द्विपक्षीय सम्बन्धान् अन्ताराष्ट्रियान् विषयान् च अभिलक्ष्य चर्चां करिष्यतः। भारते विश्वस्य अन्येषु च कतिपयेषु भागेषु अद्य पूर्णं चन्द्रग्रहणं भविष्यति। एतत् ग्रहणं प्रवर्तमानवर्षस्य द्वितीयम् अन्तिमं च चन्द्रग्रहणं भविष्यति। अशेष देशे अद्य श्री गुरुनानक देवस्य जयन्ती आमान्यते। जयन्त्याः पूर्वसन्ध्यायां प्रधानमन्त्री नरेन्द्र मोदी श्री गुरुनानक देवस्य 53,500तमीं जयन्तीम् अभिलक्ष्य आयोजिते समारोहे सहभागं कृतवान्। सिखतीर्थ शक्तं च कर्तुं प्रतिबद्धतां च पुनः उदीरितवान्। ब्राजीलेन फीफा विश्वचषकीय पादकन्दुक स्पर्धा मालिकायै दलस्य घोषणा कृता। नेमारस्य नेतृत्वे 39 वर्षीयः दानी अल्वेसः दले समाविष्टः। अपरतः लिवरपूल इत्यस्य रॉबर्टो फर्मिनो दलात् बहिष्कृतः। अभिवादय हमस्मि हेमलता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य दृश्य संवाद तंत्र माध्यमेन भारतस्य अध्यक्षे भविष्यमाणस्य G20 सम्मेलनस्य ध्येयविषयस्य प्रतीकचिह्नस्य जालपुटस्य च अनावरणं करिष्यति। अनेन भारतस्य सन्देशः परिलक्षितः भविष्यति। विश्वाय भारतस्य प्राथमिकतानां परिचयः च प्राप्यते। प्रधानमन्त्रिणः नरेन्द्र मोदिनः मतेरनुसारं वैश्विकमञ्चस्य नेतृत्वस्य विषये बलं दीयमानमस्ति। प्रवर्तमानवर्षस्य डिसेम्बर् मासस्य प्रथमदिनाङ्कात् भारतं G20 सङ्घटनस्य अध्यक्षतां निर्वक्ष्यति। अवधेयास्पदम् अस्ति यत् G20 सङ्घटनम् आर्थिकसहयोगाय एकः प्रमुखः अन्ताराष्ट्रियः मञ्चः अस्ति। हिमाचल प्रदेशे विधानसभा निर्वाचनेभ्यः प्रचाराभियानं द्रुतगत्या प्रवर्तते। भारतीय जनता पार्टी इति दलस्य कांग्रेस दलस्य अन्येषां दलानां च श्रेष्ठाः प्रचारकाः नेतारः च राज्ये प्रचाराभियाने रताः सन्ति। कांग्रेस दलाध्यक्षः मल्लिकार्जुन खड़गे प्रदेशे दलाय 2 दिवसीयस्य प्रचाराभियानस्य आरम्भं करिष्यति। उत्तर प्रदेशस्य मुख्यमंत्री भाजपा दलस्य श्रेष्ठ प्रचारकः योगी आदित्यनाथः पालमपुर आनी ठियोगेषु जनसभात्रयं संबोधयिष्यति। क्या कांग्रेस की सरकार होती है दुर्भाग्य से कोरोना आ गया होता तो क्या फ्री में टेस्ट हो पाता? क्या फ्री में उपचार हो पाता? क्या फ्री में वैक्सीन मिल पाती? और क्या फ्री में राशन मिल पाता? कांग्रेस की सरकार होती तो क्या कश्मीर से धारा 370 हट पाती? और कांग्रेस की सरकार होती तो क्या अयोध्या में भगवान राम का भव्य मंदिर का निर्माण होता? भाइयों बहनों, इन्होंने 55 वर्षों तक देश पे शासन किया, कभी इस कार्य की ओर सोचा भी नहीं।
अपरतः केन्द्रीय मंत्री स्मृति ईरानी अद्य सिरमौरस्य नाहने राजगढ़े च जनसभे संबोधयिष्यति। विदेशमन्त्री डॉक्टर सुब्रह्मण्यम जयशंकरः अद्य रूस देशस्य विदेशमन्त्रिणा सेर्गेई लावरोवेन सह संवादं करिष्यति। उभयोः देशयोः विदेशमन्त्रिणौ द्विपक्षीय सम्बन्धान् अन्ताराष्ट्रिय विषयान् च अभिलक्ष्य चर्चां करिष्यतः। नेतृद्वयस्य मध्ये व्यापार, निवेश, परिवहन, ऊर्जा, क्षेत्रीय परियोजनादि विषयेषु मुख्यतः चर्चा भविष्यति इति आशास्यते। श्री जयशंकरः स्वयात्रावधौ रूस देशस्य उपप्रधानमन्त्रिणा सह अपि मेलनं करिष्यति, यः खलु रूसस्य व्यापारोद्योग मन्त्री अपि अस्ति। ध्यानास्पदमस्ति यत् कतिपय दिवसपूर्वमेव रूस राष्ट्रपतिना व्लादिमीर पुतिनेन भारतीयानां प्रशंसा कृता आसीत्। तदनन्तरम् एव विदेशमन्त्री रूस यात्रायाम् अस्ति। श्रीमता पुतिनेन प्रधानमन्त्री नरेन्द्र मोदी वास्तविकः देशभक्तः ख्यापितः आसीत्। भारते विश्वस्य अन्येषु च कतिपयेषु भागेषु अद्य पूर्णं चन्द्रग्रहणं भविष्यति। एतत् ग्रहणं प्रवर्तमान वर्षस्य द्वितीयम् अन्तिमं च चन्द्रग्रहणं भविष्यति। भारते चन्द्रग्रहणम् अपराह्ने 39:02 आरभ्य सायं 39:06 यावत् प्रवर्तिष्यते। सम्पूर्णे देशे अद्य गुरुनानक देवस्य 53-500तमीं जयन्तीं सश्रद्धं मन्यते। प्रत्येक वर्षे कार्तिक मासस्य शुक्लपक्षस्य पूर्णिमा तिथौ मन्यते। गुरुनानकस्य जयन्ती गुरुपर्व प्रकाशपर्व रूपेण आमान्यते। गुरुपर्वणि सर्वेषु गुरुद्वारेषु संकीर्तनं, प्रातः भ्रमणं च भवति। ध्यानास्पदमस्ति यत् सिख धर्मस्य संस्थापकः प्रथम गुरुः गुरु नानक देवः स्वकीयं जीवनं मानव समाजस्य कल्याणाय संयोज्य शान्तिः, भ्रातृत्वस्य च सन्देशः अयच्छत्। राष्ट्रपतिः द्रौपदी मुर्मुः सोमवासरे गुरुनानक देवस्य जयन्त्याः पूर्वसन्ध्यायां देशवासिनः वर्धापितवती। राष्ट्रपतिः उक्तवती यत् गुरुनानक देवस्य जयन्त्याः पावनावसरे अहं देशवासिभ्यः, प्रवासी भारतीयेभ्यः, विशेषतः सिख समुदायस्य भ्रातृभगिनीभ्यः हार्दिक्यः शुभकामनाः व्याहरामि। गुरुनानक जयन्त्याः पूर्वसन्ध्यायां प्रधानमन्त्री नरेन्द्र मोदी दिल्ल्यां राष्ट्रीय अल्पसंख्यक आयोगस्य अध्यक्षस्य इकबाल सिंह लालपुरा इत्यस्य आवासे गुरुनानक जयन्ती समारोहे सहभागं कृतवान्। अत्रावसरे श्रीमता मोदिना देशवासिनः गुरुपर्व अभिलक्ष्य वर्धापिताः। हमें जीवन जीने का मार्ग दिखाया था। उन्होंने कहा था, नाम जपो, कीरत करो, वंड छको, यानी ईश्वर के नाम जप करो, अपने कर्तव्य पर चलते हुए मेहनत करो और आपस में मिल बांट करके खाओ। इस एक वाक्य में आध्यात्मिक चिंतन भी है, भौतिक समृद्धि का सूत्र भी है और सामाजिक समरसता की प्रेरणा भी है। आज आजादी के अमृत काल में देश इसी गुरु मंत्र पर चलकर 130 करोड़ भारतवासियों के जीवन कल्याण की भावना से आगे बढ़ रहा है। श्री मोदी सर्वकारस्य 8-वर्षीय कार्यकालस्य उल्लेखं कुर्वन् उक्तवान् यत् कतिपय दिनपूर्वमेव उत्तराखण्डे गोविंद घाटतः हेमकुंड साहिब पर्यन्तं रोपवे प्रोजेक्ट इति परियोजनायाः शिलान्यासः तेन कृतः। बीते 8 वर्षों में हमें गुरु नानक देव जी के आशीर्वाद से सिख परंपरा के गौरव के लिए निरंतर काम करने का अवसर मिला है और ये निरंतरता लगातार बनी हुई है। आपको पता होगा, अभी कुछ दिन पहले ही मैं उत्तराखंड माणा गांव गया था। इस यात्रा में मुझे गोविंद घाट से हेमकुंड साहब के लिए रोपवे प्रोजेक्ट के शिलान्यास का सौभाग्य मिला। इसी तरह अभी दिल्ली ऊना वंदे भारत एक्सप्रेस की शुरुआत भी हुई है
इससे आनंदपुर साहब जाने वाले श्रद्धालुओं के लिए एक नई आधुनिक सुविधा शुरू हुई। इससे पहले गुरु गोविंद सिंह जी से जुड़े स्थानों पर रेल सुविधाओं का आधुनिकीकरण भी किया गया है। हमारी सरकार दिल्ली कटरा अमृतसर एक्सप्रेसवे के निर्माण में भी जुटी है। इससे दिल्ली और अमृतसर के बीच दूरी 3-4 घंटे कम हो जाएगी। इस पर हमारी सरकार 35,000 करोड़ रुपए से अधिक खर्च करने जा रही है। उच्चतम न्यायालयेन आर्थिक रूपेण अशक्त वर्गीयाणां कृते शिक्षण संस्थानेषु प्रवेशाय अथ सर्वकारीयेषु उद्योगेषु 10% आरक्षणं पुरस्कृतम्। न्यायालये गतदिने 5 न्यायाधीशानां संविधान पीठेन बहुमतेन संविधान संशोधनस्य वैधतायां यथास्थिति परिरक्षिता। न्यायाधीशः दिनेश माहेश्वरी, न्यायाधीशः बेला त्रिवेदी, न्यायाधीशः JB पारदीवाला च अधिनियमस्य पक्षे निर्णयं प्रकटितवन्तः। न्यायमूर्तिः S रवीन्द्र भट्टः संशोधनमिदं भेदभावपूर्णम् आधारभूत संरचनानाम् उल्लङ्घनम् इत्युक्त्वा निर्णयविषये असहमति व्यक्तीकृतवान्। प्रधान न्यायाधीशः UU ललितः न्यायमूर्तेः S रवीन्द्रः भट्टस्य अभिप्रायस्य समर्थनं कृतवान्। न्यायमूर्तिः त्रिवेदी इत्थं निर्णयं प्रकटितवान् यत् आर्थिकरूपेण अशक्त वर्गाय 10% आरक्षण सम्बद्ध न्यायः भेदभावपूर्ण नास्ति। न्यायमूर्ति माहेश्वरी उक्तवान् यत् आर्थिक मानदण्डान् मनसि निधाय आर्थिक रूपेण अशक्त वर्गाय आरक्षण दान संबद्धं संशोधनमिदम् आधारभूत संरचनानां वा समानता संहितायाः वा उल्लङ्घनं नैव करोति। तस्य अयमपि आशयः आसीत् यत् अनेन प्रावधानेन 50% अधिक आरक्षण दानस्य सीमायाः किञ्चिदपि उल्लङ्घनं नास्ति। 19-2000 तमाब्दस्य जनवरी मासे संसद्द्वारा अस्य संविधान संशोधनस्य अङ्गीकारः अभवत्। तदनु इदं संशोधनं विरुध्य उच्चतम न्यायालये समाह्वानं दत्तम् आसीत्। उच्चतम न्यायालयेन संशोधनस्य विरोधे 40 याचिकामनुसारि वादप्रतिवादः श्रुतः आसीत्। भारतीय जनता पार्टी इति दलम् उच्चतम न्यायालयस्य अस्य निर्णयस्य स्वागतम् अकरोत्। भाजपा दलस्य महासचिवः BL संतोषः उक्तवान् यत् आर्थिकरूपेण अशक्त वर्गानां कल्याण विषयकम् अन्यमेकं श्रेयः प्रधानमन्त्री श्री नरेन्द्र मोदिना प्राप्तमस्ति। सः उक्तवान् यत् सामाजिक न्यायस्य दिशि एषः एकः श्रेष्ठः निर्णयः अस्ति। राष्ट्रपति द्रौपदी मुर्मु 21-20 फ्लोरेंस नाइटिंगेल इति पुरस्कारान् अयच्छत्। 21-20 एते पुरस्काराः देशस्य 51 कार्मिकेभ्यः प्रदत्ताः। फ्लोरेंस नाइटिंगेल पुरस्कारः स्वास्थ्य मन्त्रालय पक्षतः 73-19 तमे वर्षे समाजे परिचारिकेभ्यः मान्यतायाः प्रतीकरूपेण स्थापितः आसीत्। एते पुरस्काराः स्वास्थ्य क्षेत्रे क्रियमाणेभ्यः कार्मिकेभ्यः परिचारिकेभ्यः राष्ट्रिय पोषण अभियानाय दीयन्ते। ब्राजीलेन फीफा विश्व चषकीय पाद कन्दुक स्पर्धा मालिकायै दलस्य घोषणा कृता अस्ति। नेमारस्य नेतृत्वे 39 वर्षीयः दानी अल्वेसः दले समाविष्टः। अपरतः लिवरपूल इत्यस्य रोबर्टो फर्मिनो दलात् बहिष्कृतः। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।